ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్య నమ మాత్రే నమ శ్రీ శివ షడక్షర స్తోత్రం హర మహాదేవ షడక్షరాలు అనగా ఓం నీ వ ఈ ఒక్కొక్క అక్షరం ఎంతో శక్తివంతమైనదని పండితులు చెప్తుంటారు శ్రీ శంకరాచార్యకృత షడక్షర శివ స్తోత్రాన్ని నిత్యం భక్తితో పఠించిన లేదా విన్న సకల కోరికలు తీరుతాయి అపమృత్యువు దరి చేరదు అంత్యకాలంలో శివ సాయుధ్యం దక్కుతందిన కూడా పెద్దలు చెప్తున్నారు శుభమస్తు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు పాత్రలు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీ శివ క్షడక్షర స్తోత్రం रुद्रयामले कारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओङ्काराय नमो नमः नमन्ति ऋषयो देवा नमन्त्यप्सरसां गणाः नरा नमन्ति देवेशं नकाराय नमो नमः महादेवं महात्मानं महाध्यानपरायणं महापापहरं देवं मकाराय नमो नमः शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः वाहनं वृषभोयस्य वासुकिः कण्ठभूषणं वामे शक्तिधरं देवं वकाराय नमो नमः यत्र यत्र स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः षडक्षरमिदं स्तोत्रं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते श्रीमच्छङ्कराचार्यकृतम् ओङ्कारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मात् ओङ्काराय नमो नमः ॐ नं नमन्ति मुनयः सर्वे नमन्त्यप्सरसां गणाः नराणामादिदेवाय नकाराय नमो नमः ॐ महत्तत्त्वं महादेवप्रियं ज्ञानप्रदं परम् महापापहरं तस्मान् मकाराय नमो नमः ॐ शिं शिवं शान्तं शिवाकारं शिवानुग्रहकारणं महापापहरं तस्माच्छिकाराय नमो नमः ॐ वा वाहनं वृषभोयस्य वासुतिः कण्ठभूषणं वामे मे शक्तिधरं देवं वकाराय नमो नमः ॐ यं यकारे देवो यकारं परमं शुभं यं नित्यं परमानन्दं यकाराय नमो नमः यः क्षीरां बुदिमन्थनो धवा महालाहलम्भीकरं महा दृष्ट्वा तत्र पलायितात् सुरगणान्नारायणान् दीन्ददा सम्पीत्वा परिपालयज्जगदिदं विश्वाधिकं शङ्करं सेव्यो नः सकलापदां परिहरन् कैलासवासी विभुः षडक्षरमिदं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयम् नास्ति हपमृत्युभयम् कुतः यत्कृत्यं तन्न कृतं यत् कृत्यवत्तदाचरितम् उभयोः प्रायश्चित्तं शिव तव नामाक्षरद्वयोच्चरितं शिव शिवेति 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 वा भव भवेति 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 वा हर हरेति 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 वा भज मनः शिवमेव निरन्तरम् इति श्रीमच्छङ्कराचार्यकृतशिवषडक्षरीस्तोत्रं सम्पूर्णम् यदक्षरपदभ्रष्टं मात्रा हीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा प्रसीदपरमेश्वर सर्वं श्रीशिवार्पणमस्तु